श्रीमद्रामायणे आदिकाव्ये किष्किन्धाकाण्डे षट्षष्टितमः सर्गः। अनेकशतसाहस्रीं विषण्णां हरिवाहिनीं जाम्बवान् समुदीक्ष्यैवं हनूमन्तमथाब्रवीत्। वीर वानरलोकस्य सर्वशास्त्रविदाम्बरा तूष्णीमेकान्तमाश्रित्य हनूमन् किं न जल्पसि। हनूमन् हरिराजस्य सुग्रीवस्य समोह्यसि रामलक्ष्मणयोश्चापि तेजसा च बलेन च। अरिष्टनेमिनः पुत्रः वैनतेयो महाबलः गरुत्मानिति विख्यातः उत्तमः सर्वपक्षिणाम्। बहुशो हि मया दृष्टः सागरे स महाबलः भुजङ्गानुद्धरन् पक्षी महावेगो महायशाः। पक्षयोर्यद्बलं तस्य तावद्भुजबलं तव विक्रमश्चापि तेजश्च न ते तेनापहीयते। बलं बुद्धिश्च तेजश्च सत्वं च हरिपुङ्गवा विशिष्टं सर्वभूतेषु किमात्मानं न सज्जसे। अप्सराप्सरसां श्रेष्ठा विख्याता पुञ्जिकस्थला अञ्जनेति परिख्याता पत्नी केसरिणो हरेः। विख्याता त्रिषु लोकेषु रूपेणाप्रतिमा भुवि अभिशापादभूत्तात वानरी कामरूपिणी। दुहिता वानरेन्द्रस्य कुञ्जरस्य महात्मनः मानुषं विग्रहं कृत्वा रूपयौवनशालिनी विचित्रमाल्याभरणा कदाचित् क्षौमधारिणी अचरत्पर्वतस्याग्रे प्रावृडम्बुदसन्निभे। तस्या वस्त्रं विशालाक्ष्याः पीतरक्तदशं शुभम् स्थितायाः पर्वतस्याग्रे मारुतोपाहरच्छनैः। स ददर्श ततस्तस्याः वृत्तावूरू सुसंहतौ स्तनौ च पीनौ सहितौ सुजातं चारुचाननम्। तां विशालायतश्रोणीं तनुमध्यां यशस्विनीं दृष्ट्वैव शुभसर्वाङ्गीं पवनः काममोहितः। स तां भुजाभ्यां दीर्घाभ्यां पर्यश्वजतमारुतः मन्मथाविष्टसर्वाङ्गः गतात्मा तामनिन्दिताम्। सा तु तत्रैव सम्भ्रान्ता सुव्रता वाक्यमब्रवीत् एकपत्नीव्रतमिदं को नाशयितुमिच्छति। अञ्जनाया वचः श्रुत्वा मारुतः प्रत्यभाषत न त्वां हिंसामि शुश्रोणि
मा भूत्ते मनसो भयम् मनसास्मि गतो यत्त्वां परिष्वज्य यशस्विनी वीर्यवान् बुद्धिसम्पन्नः तव पुत्रो भविष्यति महासत्त्वो महातेजाः महाबलपराक्रमः लङ्घने प्लवने चैव भविष्यति मया समः एवमुक्ता ततस्तुष्टा जननी ते महाकपे गुहायां त्वां महाबाहो प्रजग्ने प्लवगर्षभम् अभ्युत्थितं ततः सूर्यं बालो दृष्ट्वा महावने फलं चेति जिघृक्षुस्त्वम् उत्प्लुत्याभ्युदितो दिवम् शतानि त्रीणि गत्वाथ योजनानां महाकपे तेजसा तस्य निर्धूतः न विषादं गतस्ततः त्वामप्युपगतं तूर्णम् अन्तरिक्षं महाकपे क्षिप्तमिन्द्रेण ते वज्रं कोपाविष्टेन धीमता तदा शैलाग्रशिखरे वामोहनुरभज्यत ततो हि नामधेयं ते हनुमानिति कीर्तितम् ततस्त्वां निहतं दृष्ट्वा वायुः गन्धर्वः स्वयं त्रैलोक्ये भृशसंक्रुद्धः न ववौ वै प्रभञ्जनः सम्भ्रान्ताश्च सुराः सर्वे त्रैलोक्ये क्षोभिते सति प्रसादयन्ति संक्रुद्धं मारुतं भुवनेश्वराः प्रसादिते च पवने ब्रह्मा तुभ्यं वरं ददौ अशस्त्रवध्यतां तात समरे सत्यविक्रमा वज्रस्य च निपातेन विरुजं त्वां समीक्ष्य च सहस्रनेत्रः प्रीतात्मा ददौ ते वरमुत्तमम् स्वच्छन्दतश्च मरणं तव स्यादिति वै प्रभो सत्वं केसरिणः पुत्रः क्षेत्रजो भीमविक्रमः मारुतस्यौरसः पुत्रः तेजसा चापि तत्समः त्वं हि वायुसुतो वत्स प्लवने चापि तत्समः वयमद्य गतप्राणाः भवानस्मासु साम्प्रतं दाक्ष्यविक्रमसम्पन्नः कपिराज इवापरः त्रिविक्रमे मया ताता सशैलवनकानना त्रिसप्तकृत्वः पृथिवी परिक्रान्ता प्रदक्षिणम् तदा चौषधयोऽस्माभिः सञ्चिता देवशासनात् निर्मथ्यममृतं याभिः तदानीं नो महद्बलम् स इदानीमहं वृद्धः परिहीनपराक्रमः साम्प्रतं कालमस्माकं भवान् सर्वगुणान्वितः तद्विजृम्भस्व विक्रान्त प्लवतामुत्तमो ह्यसि त्वद्वीर्यं द्रष्टुकामा हि सर्वा वानरवाहिनी उत्तिष्ठ हरिशार्दूला
लङ्घयस्व महार्णवम् पराहि सर्वभूतानां हनुमन्या गतिस्तव विषण्णा हरयः सर्वे हनुमन् किमुपेक्षसे विक्रमस्व महावेगा विष्णुस्त्रीन् विक्रमानिव ततः कपीनां वृषभेण चोदितः प्रतीतवेगः पवनात्मजः कपिः प्रहर्षयंस्तां हरिवीरवाहिनीं चकाररूपं महदात्मनस्तदा इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 66तमः सर्गः।